पुमान् पुंसः परिजातो श्वत्थः खदिरादधि सहन्दुशत्रून्मामकान् यानहन्वेष्मि च माम् तानश्वत्थनिशिरोणीः रतरोऽन्वै बाधतो धतः इन्द्रेण मृतघ्नामेदीमित्रेण वरुणेन च यथाश्वत्थनिर्भानोऽन्तरमहत्यर्णवे एवातान् सर्वान् निर्भङ्गियानहन्वेष्मि च माम् यः सह मानश्चरासि सा सहानै वर्षभः तेनाश्वत्थत्वया वयम् सपत्नान् सहिषीमहि सिनात्वेनान्निर्हृतिरमृत्योः पाशैरमोक्यैः अश्वत्थशत्रून्मामकान् यानहन्वेष्मि च माम् यथाश्वत्थवानस्पत्यानारोहन् गृणशेखरान् एवामे शतरोर्मूर्धानम् विषभग्बिन्दुसहस्वजा ते धराञ्च प्रप्लवन्तान् छिन्नानौरीव बन्धनात् न वै बाधप्राणुक्तानाम् पुनरस्ति निवर्तनम् प्रैणान्नुदे मनसा प्रचित्तेनोत ब्रह्मणा प्रैणान् वृक्षस्य शाखायाश्वत्थस्य अनुदामहे हरि ओम् पुमान् पुंसः परिजातो श्वत्थः खदिरादधि सहन्दुशत्रून्मामकान् यानहन्वेष्मि च माम् तानश्वत्थनिशिरोणीः रतरोऽन्वै बाधतो धतः इन्द्रेण मृतघ्नामेदीमित्रेण वरुणेन च यथाश्वत्थनिर्भानोऽन्तरमहत्यर्णवे एवातान् सर्वान् निर्भङ्गियानहन्वेष्मि च माम् यः सह मानश्चरासि सा सहानै वर्षभः तेनाश्वत्थत्वया वयम् सपत्नान् सहिषीमहि सिनात्वेनान्निर्हृतिरमृत्योः पाशैरमोक्यैः अश्वत्थशत्रून्मामकान् यानहन्वेष्मि च माम् यथाश्वत्थवानस्पत्यानारोहन् गृणशेखरान् एवामे शतरोर्मूर्धानम् विषभग्बिन्दुसहस्वजा ते धराञ्च प्रप्लवन्तान् छिन्नानौरीव बन्धनात् न वै बाधप्राणुक्तानाम् पुनरस्ति निवर्तनम् प्रैणान्नुदे मनसा प्रचित्तेनोत ब्रह्मणा प्रैणान् वृक्षस्य शाखायाश्वत्थस्य अनुदामहे हरि ओम् पुमान् पुंसः परिजातो श्वत्थः खदिरादधि सहन्दुशत्रून्मामकान् यानहन्वेष्मि च माम् तानश्वत्थनिशिरोणीः रतरोऽन्वै बाधतो धतः इन्द्रेण मृतघ्नामेदीमित्रेण वरुणेन च यथाश्वत्थनिर्भानोऽन्तरमहत्यर्णवे एवातान् सर्वान् निर्भङ्गियानहन्वेष्मि च माम् यः सह मानश्चरासि सा सहानै वर्षभः तेनाश्वत्थत्वया वयम् सपत्नान् सहिषीमहि सिनात्वेनान्निर्हृतिरमृत्योः पाशैरमोक्यैः अश्वत्थशत्रून्मामकान् यानहन्वेष्मि च माम् यथाश्वत्थवानस्पत्यानारोहन् गृणशेखरान् एवामे शतरोर्मूर्धानम् विषभग्बिन्दुसहस्वजा ते धराञ्च प्रप्लवन्तान् छिन्नानौरीव बन्धनात् न वै बाधप्राणुक्तानाम् पुनरस्ति निवर्तनम् प्रैणान्नुदे मनसा प्रचित्तेनोत ब्रह्मणा प्रैणान् वृक्षस्य शाखायाश्वत्थस्य अनुदामहे हरि